Hello. This is really a special week. Reason I was deciding a long time to dedicate time for medication. Of course, as usual, what happened with my other resolutions, same thing used to happen. After few days, I will be taking break. Some transformation happened last month, in month of February. I did assist doing the part one of the art of living course. Along with the participants, I decided to complete the 40 days sadhana. Day one happened. Second day, I was about to break my vow. But literally, I would say, Puja Arun Guruji called and he said, "Did you do your sadhana today?" Really gave me, opened my eyes. And I said, "Okay, let me do it now." It was 10:30 in the night, but I did. His train continued 40 days, which never happened before. And I feel so happy, fulfilled in the mind. I did my resolution or my vow for continuous 40 days. So this is the tribute. I'm going to record the Guru Sadhana and the Mantra Putpanjali at the end. So this is what about it. I will chant the Ganesh Stotra to start with, and then uh, Guru Padukamrut Shloka, and then the Nirvanashtaka. Om Bhadram Karnebihi Shrunuyam Devaha Bhadram Pashyemakshabhyajatraha Sthirarangaihi Stushtuvasastanubihi व्यशेम देवहितं यदायुः ॐ स्वस्तिनिन्द्रो वृद्धश्रवः स्वस्ति नो पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलिद्वं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवरोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वां वाङ्मयस्त्वं चिन्मयः त्वमावनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि
त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् पकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दूरुत्तररूपम् नादः सन्धानम् सहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्युत्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैर्सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्याद्यौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतद् अथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्राप्तः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानो पविघ्नो भवति धर्म अर्थ काम मोक्षं च विन्दति इदमथर्वशीर्षम् अशिष्याय न देयम्
यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिं विषञ्चति स वाग्मी भवति चतुर्थ्यामनश्चण्डपति स विद्यावान् भवति यो मोदकः सहस्रेण यजति स वाञ्छितं फलं वाप्नोति यः साज्यसमिदभिरजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निध्वा जप्त्वा सिद्धमन्त्रो भवति महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाविघ्नात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति इति एवं वेद इत्युपनिषद् ओम. Okay, so I will chant now the Guru Paduka shloka. अनंत संसार समुद्र तार नौकायिताभ्याम गुरु भक्तिदाभ्याम वैराग्य साम्राज्य द पूजनाभ्याम नमो नमः श्री गुरुपादुकाभ्याम कवित्ववाराशिनिशाकराभ्याम दौर्भाग्यदावां बुधमालिकाभ्याम दूरीकृतानम्रविपत्तिताभ्याम नमो नमः श्री गुरुपादुकाभ्याम नताययो श्रीपतितां समीयुः कदाचिदप्याशु दरिद्रवर्याः मूकाश्च वाचस्पतितां हिताभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नालीकनीकाशपदाहृताभ्याम् नानाविमोहादिनिवारिकाभ्याम् नमज्जनाभीष्टततिप्रदाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नृपालिमौलिव्रजरत्नकान्ति सरिद्विराजच्छशकन्यकाभ्याम् नृपत्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्याम् आपान्धकारार्कपरम्पराभ्याम् तापत्रयाहीन्द्रखगेश्वराभ्याम् जाड्याभिसंशोषणवाडवाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् शमादिषट्कप्रदवैभवाभ्याम् समाधिदानव्रतदीक्षिताभ्याम् रमाधवान्ध्रिस्थिरभक्तिदाभ्याम्
नमो नमः श्री गुरुपादुकाभ्याम् स्वार्चापराणामखिलेष्टदाभ्याम् स्वाहा सहायाक्षधुरन्धराभ्याम् स्वान्ताच्च भावप्रदपूजनाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् कामादिसर्पव्रजगारुडाभ्याम् विवेकवैराग्यनिधिप्रदाभ्याम् बोधप्रदाभ्यामृतमोक्षदाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम्. Okay. After this, I'm going to chant the Nirvana Ashtakam. Oh, मनोबुद्ध्यहङ्कार चित्तानि नाहम् ॐ न च श्रोत्रजिह्वे न च घ्राणनेत्रे ॐ न च व्योमभूमिर्न तेजो न वायुः चिदानन्दरूपः शिवोऽहं शिवोऽहम् ॐ चिदानन्दरूपः शिवोऽहं शिवोऽहं शिवोऽहम् न च प्राणसंज्ञो न वै पञ्चवायुः न वा सप्तधातुर्न वा पञ्चकोशः ॐ न वा पाणिपादं न चोपस्थपायु चिदानन्दरूपः शिवोऽहं शिवोऽहम् ॐ चिदानन्दरूपः शिवोऽहं शिवोऽहं शिवोऽहम् न मे द्वेषरागौ न मे लोभमोहौ मदो नैव मे नैव मात्सर्यभावः ॐ न मे द्वेषरागौ न मे लोभमोहौ मदो नैव मे नैव मात्सर्यभावः न धर्मो न चार्थो न कामो न मोक्षः चिदानन्दरूपः शिवोऽहं शिवोऽहम् ॐ चिदानन्दरूपः शिवोऽहं शिवोऽहं शिवोऽहम् न पुण्यं न पापं न सौख्यं न दुःखम् ॐ न मन्त्रो न तीर्थं न वेदा न यज्ञः ॐ अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूपः शिवोऽहं शिवोऽहम् ॐ चिदानन्दरूपः
शिवोऽहं शिवोऽहं शिवोऽहम् न मे मृत्युशङ्का न मे जातिभेदः ॐ पिता नैव मे नैव माता न जन्मः ॐ न बन्धुर्न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूपः शिवोऽहं शिवोऽहम् ॐ चिदानन्दरूपः शिवोऽहं शिवोऽहं शिवोऽहम् अहं निर्विकल्पो निराकाररूपो विभुत्वाच्च सर्वत्र सर्वेन्द्रियाणाम् ॐ अहं निर्विकल्पो निराकाररूपो विभुत्वाच्च सर्वत्र सर्वेन्द्रियाणां सदा मे समत्वं न न मुक्तिर्न बन्धः चिदानन्दरूपः शिवोऽहं शिवोऽहम् ॐ चिदानन्दरूपः शिवोऽहं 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 शिवोऽहम्. Okay, so that concludes, and it was a pleasant, really pleasant journey of meditation for 40 days. I know I was feeling a pressure like a strict master is looking at his pupil. So I felt that way, and that pressurized me. I never, whatever time it was, some days even it was 11 o'clock p.m., but I completed, and I posted in the chat that yes, I did the meditation. So it was really great feeling. Apart from that, I completed the 100 steps of Sahaj uh, daily practice. It was so fulfilling. Uh, in today's world, we know we are not worried about the viruses or the bacteria. Rather, we worried more about the stress. What is the most killing factor in today's era, the AI era? That is stress. That is inside your mind. Mind is the projection of brain. It is not easy, not medication. Meditation is the real remedy. I believe this message needs to go to the from youth till all the ages. And meditation is not about the spirituality. You don't need to think about any creator. You don't. Meditation is for your mind, for yourself, for your sake. The one sitting inside your mind, you want to call him what? I would call him creator or the God. Do you want to call something else? Whatever it is, please, that's the one we are doing meditation for that. Calm it down. And that's what is about the stress. This was my journey of the last 40 days, and it was so fulfilling. Meditation journey never ends. Rather, every stepping stone or every stopping stone, it directs us to go further, take the next mile. You have to go miles and miles before you sleep. That in Shelley's words, if you want to say that. Thank you. Thanks for sharing with my journey. I hope you will start yours. Thank you.